श्रीहनुमदृष्टाविंशतीनां स्तोत्रम्। ब्रह्मोवाच सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च
लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः
वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा ॐ हनुमान अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता
भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकश्चैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकश्चैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकश्चैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकश्चैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीसतारकश्चैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृज्जपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। सुन्दरं हनुमान्मन्त्रमिदमेव हरीश्वरा। ॐ हनुमान् अञ्जनासुनुः वायुपुत्रो महाबलः
कपीन्द्रो पिङ्गलाक्षश्च लङ्कादीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षिहन्ता रामसखा रामकार्ये धुरन्धर महोसद्गिरेहारी वानरप्राणदायकः वागीशतारकस्यैव मैनागिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रिप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्ये कृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। श्रीहनुमदृष्टाविंशतिनामस्तोत्रम्।